ಅನಂತಸ್ತ ಜೀವಾ ಯತೋ ನಿರ್ಗುಣದ ಪ್ರಮೇಯ ಗುಣಸ್ತೆ ಯತೋ ಭಾತಿ ಸರ್ವಂ ತ್ರಿಧಾ ಭೇದ ಭಿನ್ನಂ ಸದಾ ತೌ ಗಣೇಶಂ ನಮಃ ಭಜಾಮಃ ಸದಾ ತೌ ಗಣೇಶಂ ನಮಃ ಭಜಾಮಃ ಪರಮಸುಂದರಂ ಏಕದಂತಂ ತಮಾಕು ವಾಹನಂ ಪ್ರಣಮ್ಯ ಅದ್ಯ ನಮಾಮಿ ರಾಮಂ ರಘುವಂಶನಾಥಂ ಸಾಪ್ತಾಹಿಕ ವಿಷಯ ಅವಲಂಬ್ಯ ಕಿಂಚಿತ್ ಪುನಃ ವಿವಕ್ಷುರಸ್ಮಿ. ಸಂಸ್ಕೃತ ಸಂಸಾಧಕ ಸಂಘದ್ವಾರ ಏಷಃ ಸಾಪ್ತಾಹಿಕ ವಿಷಯಸ್ಯ ಉಪಕ್ರಮಃ. ಸ್ವಾಭಾವಿಕತೆಯಾ ವಿವಿಧ ವಿಷಯಾನಾಂ ಯತ್ ವಕ್ತವ್ಯಂ ತತ್ ಶ್ರುತ್ವಾ ಸತ್ಯಂ ಖಲು ಮಮುದ್ಯತೆ ಮೇ ಚೇತಃ. ಸಾಂಪ್ರತಂ ಅಸ್ಮಿನ್ ಸಪ್ತಾಹೆ ಚೈತ್ರ ಮಾಸಃ ಮಧುಮಾಸಃ ಮಾಸೇಸ್ಮಿನ್ ಸಿತೇ ಪಕ್ಷೆ ನವಮ್ಯಾಂ ಮರ್ಯಾದಾ ಪುರುಷೋತ್ತಮಃ ಶ್ರೀರಾಮಃ ತೇಷಾಂ ಪ್ರಾದುರ್ಭಾವ ತಿಥಿಃ ಯಥಾ ಚೋಕ್ತಂ ತುಲಸಿದಾಸೇನ ಮಧು ಮಾಸ ಪುನೀತ ತತ್ರಾಪಿ ಶುಕ್ಲ ಪಕ್ಷ ನವಮಿ ತಿಥಿ ಅಭಿಜೀತ ನಕ್ಷತ್ರ. ಸಂಪ್ರತಂ ಅಹಂ ಸಂಸ್ಕೃತ ಸಂಸಾಧಕ ಸಂಘ ಪ್ರದತ್ತಃ ಯಹ ವಿಷಯಃ ತಂ ವಿಷಯಂ ಅವಲಂಬ್ಯ ಯದಿ ಸರ್ವಪ್ರಥಮಂ ವಿಚಾರಯಾಮಿ ಚೇತ್ ಅಹಂ ರಘುವಂಶನಾಥಂ ತಂ ಶ್ರೀರಾಮಂ ನಮಾಮಿ. ಯಹ ಮರ್ಯಾದಾ ಪುರುಷೋತ್ತಮಃ
अंशः उत्वा कीदृशं तं रघुनाथं कीदृशं तं रघुनाथं अथवा रघुवंशनाथम् अहं प्रणमामि. तर्हि रङ्गधीरम् राजीवने क्षन्तव्यः अन्तिमे चरणे तथा तल्लीनता श्रीरामदूतमिति उक्तम् अनुक्षणमेव रामदूतः एव कथयति अहो मम स्वामिनः गुणगानं भवति रघुनाथगाथा भवति परिवर्तितं श्रीरामचन्द्रं शरणं प्रपद्ये. यः लोकाधिरामः लोकः इत्युक्ते समेषामपि सर्वासामपि जातीनां सर्वेषामपि इति एकः अर्थः. अभिरामः सुन्दरः सर्वे इच्छन्ति सर्वेपि तस्मै स्निह्यन्ति. अपरः अर्थः भुः भुवः स्वः महाजनः तथैव अतल तल पातालादि अर्थात् चतुर्दश लोकानां चतुर्दश भुवनेषु एषः सर्वत्र अभिरामः सुन्दरः सर्वेषां मनसि सर्वेषु लोकेषु एषः जगदीश्वरः सुन्दरः अभिरामः मनस्सु संस्थितः अयम् त्रिभुवनकामानम् अत एव कथितम्.
लोकाभिराम रण रंग धीरम रण रंगे सम्रांगणे युद्ध भूमौ सुधैर्य संपन्न स्वाभाविकतया क्षत्रियाणां परो धर्मः लोकरंजन कामना किंतु तथैव शत्रुणां दमनं राष्ट्रहिताय रघुवंशीय राजानः सदा सर्वदा सन्नद्धः आसन् तेन विचारयन्ति स्म यत् अस्माभिः तैः सह युद्धं करणीयम् ते तदेव विचारयन्ति स्म राष्ट्रहिताय राष्ट्रसंरक्षणाय धर्मपालनाय मया युद्धं करणीयम् तत्र देवः वा दानवः ये केऽपि स्युः राष्ट्रसंरक्षणम् एषः एव परमः धर्मः तदा क्षत्रियाणां तथाविधम् औत्सुक्यं तथाविधं युद्धकरणे उत्साहसम्पन्नता शूरता स्वाभाविकतया समायाति किं त्वेषः मर्यादा पुरुषोत्तमः रामः धीरः अहं तं धीरं नमामि अहं तं लोकाभिरामं नमामि धीरतायाः यतो हि सुदीर्घकालेऽपि विक्रियां न याति धीरपुरुषाः विकृतिं न गच्छन्ति सज्जनाः धैर्यवन्तः क्लिष्टोऽपि सज्जनजनः न जहाति शान्तिम् सर्वं पूर्वापरं ससन्दर्भं संवीक्ष्य समालोच्य कर्तव्यतायाः शास्त्रमतं सर्वं समालोच्य कार्यकरणं निर्णयकरणं निर्णयग्रहणं धीराणां वीरपुरुषाणां लक्षणमस्ति यथा क्लिष्टोऽपि सज्जनजनः न जहाति शान्तिं तत्र यथा चन्दनतरोः घर्षणं चन्दनतरोः प्रज्वालनं चन्दनतरोः छेदनं किन्तु चन्दनतरोः सुवासप्रदानमेव परमं लक्ष्यम् सर्वत्र धीरपुरुषाः वीरपुरुषाः कल्याणं कथं भवेत् श्रेयः सम्पादितं कथं भवेत् उत्कृष्टता कथं भवेत् सर्वेषां जीवानां
సన్నిహితం శ్రేయ తదేవ తే విచింతయంతి తదేవ తే కురువంతి తత్ర దుఃఖం యది ప్రాప్యతే చేత్ భవతు నామ ధీరాః వీరాః గంభీరాః గహనాః. కదాపి నీతి మార్గం నా ఉల్లంఘయంతి ధీర పురుషాః వీర పురుషాః తేవ ఉదార చరితాః భవంతి. అతః కథితం రణరంగ ధీరం లోకాభిరామం. ఏతాదృశం అహం రఘువంశనాథం నమామి. అగ్రే చ కథితం నేత్రం యస్య నేత్రే రాజీవ ఇత్యుక్తే కమలం. కమలపత్రాగారే నేత్రే యస్య రాజీవ నేత్రః తం రాజీవ నేత్రం. ఆకారే తో స్వాభావికతయా కమలపత్రాయతే కింతు యస్య మర్యాదా పురుషోత్తమస్య రామస్య న కేవలం ఆకృతి విశేషత్వం అపితు తృతీయ చరణే కారుణ్య రూపం కరుణాకరం తం ఇతి కథితం. నేత్రేణ అవగమ్యతే క్రోధః నేత్రేణ అవగమ్యతే భావః యతో హి అస్యాపి మర్యాదా పురుషోత్తమస్య శ్రీరామస్య రాజీవ నేత్రం కరుణాపరం. రాజీవ నేత్రం దయాపరకం కరుణాపారావారః అయం శ్రీరామః. శోభేతే నేత్రే కరుణాభరేణ భావేన యతో హి కారుణ్యమేవ సాక్షాద్ రూపం. యది కారుణ్య రూపం నచే సీతా వియోగ బహుభూతిన అపిగ్రావారోది. కారుణ్యం కీదృశం పాషాణాపి రామస్య కారుణ్యం కరుణభావః. జానాతి య స్వయం వదతి స్నేహం దయాం చ సౌఖ్యం చ యదివా జానకీమపి ఆరాధనాయ లోకస్య ముంచతో నాస్తి మే వ్యథా. మహత్పురుషాణాం హృదయం భవేత్ ఉత్పల కోమలం. కింతు వజ్రాదపి కఠోరాణి మృదూని కుసుమాదపి లోకోత్తరాణం చేతాంసి. కీదృశం కారుణ్యం అంతఃకరణ భరితం.
रामस्य जीवनं तादृशं जीवनं रामवर्णनावसरे रामस्य कारुण्यं तथा तेन भवभूतेः अपि प्रसिद्धिः कारुण्यं विदुन्ते। अत्रापि राजीवनेत्रं भक्तानाम् उपरि कीदृशो दयापरगभावः प्रजावत्सलोऽयं न्यायप्रियोऽयं लोकापवादात् सर्वथा भयम्। अत्र च द्वितीयचरणे राजीवनेत्रं रघुवंशनाथं सर्वथा अयं वंशः वयं सर्वेपि जानीमः। इक्ष्वाकोः वंशः सूर्यवंशः, किन्तु रघुवंशत्वेन प्रसिद्धिं गतः। तस्मिन् रघुवंशे एषः परमात्मा मर्यादा पुरुषोत्तमः स्वयं अवतरितः, वंशोऽयं सनाधिकृतः। तादृशं रघुवंशनाथं अत्र सम्पूर्णस्य वंशस्य नाथः स्वामी, तथापि पितृ आज्ञा पालने क्षणमपि न चिन्तितम्। अहो, अहं वनवासं गमिष्यामि, मया गन्तव्यम्, मया सह एवम् इति किमपि न चिन्तितम्, अपि तु कारुण्यरूपम् निज भक्तेषु स्वस्य वंशस्य यत् उदात्तत्वं, यतो हि रघु कुल रीति सदा चलि आई, प्राण जाय अरु बचन न जाय। वंशस्य उपरि तादृशो उदात्त भावः, उदार भावः। यस्य वंशस्य परमात्मना मर्यादा पुरुषोत्तमेन रामेण अङ्गीकारः कृतः, तस्य वंशस्य नाथस्तु अस्ति, किन्तु औदार्येण कारुण्यम्, औदार्येण एकमपि क्षणम् अविचार्य पितृः या आज्ञा, पितृराज्ञा सदा सर्वदा पालने तत्परो सञ्जातः। रामस्य उदारत्व उदात्तवृत्तिः, उदारवृत्तिः, कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं, तादृशं श्रीरामचन्द्रं श्रिया सहितः नैकविधैः
गुणैः सीतया समन्वितः तमहं श्रीरामचन्द्रं शरणं प्रपद्ये अहं रामचन्द्रस्य शरणं प्राप्तः अस्मि। मानवः यथार्थत्वेन शरणागतः भवति तदा तस्य मानवस्य सर्वविधं कुशलं स्वयं श्रीहरिः एव करोति। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहामि। अत्रापि एषः भावः श्रीरामचन्द्रं शरणं प्रपद्ये। अहं हे भगवन् भवच्चरणारविन्दयोः सम्प्राप्तः, यतो हि अपारसंसारसमुद्रः समुद्रस्मिन् समुद्र इत्युक्ते वयं जानीमः प्रथमः भयः अपारः, पारम् एव द्रष्टुं वयं न शक्नुमः। तादृशस्य अपारसंसारस्य अपारसंसारसमुद्रस्य उल्लङ्घनं बहु दुःखप्रदम्। समुद्रः इत्युक्ते कामक्रोधलोभमोहादयः, यथा समुद्रे जीवाः तथैव इमे सन्ति देहे संसारे। अशक्यं सामर्थ्याभावात् सर्वथा हे नाथ भवच्चरणारविन्दयोः अहं प्रपन्नः, पाहि मां पाहि माम् इत्युक्त्वा विरमामि, नमामि च।